सर्वेभ्यो नमस्कारः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तु ते। 30तमः श्लोकः। स्वदेहोद्भूताभिर्घृणिभिरणिमाद्याभिरभितो निषेव्ये नित्ये त्वामहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयनसमृद्धिं त्रिणयतो महासंवर्ताग्निर्विरचयति नीराजनविधिम्। पदच्छेदः। स्वदेहोद्भूताभिः घृणिभिः अणिमाद्याभिः अभितः निषेव्ये नित्ये त्वाम् अहम् इति सदा भावयति यः किम् आश्चर्यं तस्य त्रिनयनसमृद्धिं त्रिणयतः महासंवर्ताग्निः विरचयति नीराजनविधिम्। अन्वयः। हे नित्ये हे निषेव्ये स्वदेहोद्भूताभिः घृणिभिः अणिमाद्याभिः अभितः त्वां यः अहमिति सदा भावयति त्रिनयनसमृद्धिं त्रिणयतः तस्य महासंवर्ताग्निः नीराजनविधिं विरचयति किम् आश्चर्यम्। भवानी ध्यानेन साधकः ब्रह्मस्वरूपसम्पत्त्या जगत्पूज्यः भवति इति सूचयति। भवानी ध्यानं सायुज्यप्रदमिति। यः त्वां भगवतीम् अहमिति अभेदभावनया भावयति तस्य संवर्ताग्निः नीराजनविधिं विरचयति इत्युच्यते। हे नित्ये हे आद्यन्तरहिते सदा वर्तमाने अविनाशरूपे षोडश नित्यस्वरूपिणि निषेव्ये नितरां सेव्या निषेव्या सम्बुद्धौ निषेव्ये संसेव्ये सेवितुं योग्ये सेवनयोग्ये। हे नित्ये हे निषेव्ये संबोधनार्थं पदद्वयम्। अग्रे उच्यते स्वदेहोद्भूताभिः घृणिभिः। स्वस्याः देहः स्वदेहः तस्मात् उद्भूताभिः प्रादुर्भूताभिः श्रीमच्छरीरात् उत्पन्नाभिः त्वच्छरीरोत्थाभिः शरीरजाभिः। अत्र देहशब्दः देहावयवं चरणं लक्षयति इत्यपि व्याख्यायाम्। स्वदेहोद्भूताभिः घृणिभिः मयूखैः मयूखानां चरणोद्भवत्वं प्राक् उक्तम्। किरणरूपाभिः मरीचिभिः रश्मिभिः तेजोभिः स्वदेहोद्भूताः उत्पन्नाः याः कान्तयः ताः एव घृणयः किरणाः तैः इति वा। घृणिभिः अणिमाद्याभिः अणिमा गरिमा इत्यादिभिः अष्टसिद्धिभिः अणिमा प्रभृतिभिः आवरणदेवताभिः अणिमा आद्यः यासां ताः ताभिः सिद्धिभिः अणिमा गरिमा लघिमा महिमा वशित्वम् ईशित्वं प्राकाश्यं प्राप्तिः इत्यादिभिः सर्वकामप्रदायिनीभिः सिद्धिभिः ब्राह्मी माहेश्वरी कौमारी वैष्णवी वाराही माहेन्द्री चामुण्डा महालक्ष्मीभिः मातृभिः इति वा। अणिमाद्याभिः अभितः त्वाम् आवरणत्वेन अवस्थिताभिः ताभिः युक्तां त्वाम् इति शेषः।
तथा युक्तां सर्वतः अणिमाद्याभिः परिवृताम् एतादृशीम् अरुणा करुणातरङ्गिताक्षीं धृतपाशाङ्कुशपुष्पबाणचापाम् अणिमादिभिरावृता मयूखैः अहमित्येव विभावये भवानीम् इति ध्यानश्लोकं वयं श्रुतवन्तः। एतादृशीम् अहमिति अहंभावनया अभेदेन नित्यं तादात्म्यभावनां करोति यः साधकः सदा सर्वकालं भावयति ध्यानं करोति अहमिति सदा चिन्तयति यः साधकः अहंभावनया सर्वकालं भावयति एवं यः भावयति सः त्वन्मयः अपि भवति। एवं विधस्य त्रिनयनसमृद्धिं त्रिणयतः साधकस्य महासंवर्ताग्निः नीराजनविधिं विरचयति। त्रिनयनसमृद्धिं त्रीणि नयनानि मार्गाः प्रापकाः सूर्यचन्द्राग्निरूपाः यस्य दर्शनाय सः त्रिनयनः यद्वा इडा पिङ्गला सुषुम्ना मार्गाः त्रयः तद्दर्शने उपायाः इति त्रिनयनः सदाशिवः यद्वा त्रीणि नयनानि चक्षुंषि यस्य सः त्रिनयनः तस्य समृद्धिम् ऐश्वर्यं सदाशिवस्य समृद्धिं त्रिनयनस्य महादेवस्य ऐश्वर्यं सामर्थ्यं मृत्युञ्जयत्वं पवित्रत्वं निरपायित्वं व्यापनशीलत्वं पूज्यत्वं परमयोगित्वम् इत्यादि ऐश्वर्यं त्रिणयतः तृणीकुर्वतः तुच्छीकुर्वतः तृणवन्मन्यमानस्य लघूकुर्वतः तस्य साधकस्य पुरुषस्य परमयोगिनः ततोपि चैतन्यं भवति साधकस्य इति भावः। तस्य महासंवर्ताग्निः प्रलयकालाग्निः महासंवर्ते महाप्रलये यः अग्निः सः कल्पान्तपावकः नीराजनविधिं विरचयति नीराजनानुष्ठानं विरचयति प्रलयाग्निः अपि तस्य नीराजनक्रियायाम् अवस्थितः भवति। मङ्गलदीपावलिपरिभ्रमणम् आरार्तिकविधिः कर्पूराराधनम् इति वा सर्वनाशकः प्रलयानलः अपि तस्य वशवर्ती भवति इति भावः। नीराजनविधिं विरचयति करोति विधानं करोति विधत्ते इत्यत्र तस्मिन् विषये किम् आश्चर्यं किं चित्रं नास्ति आश्चर्यं न किञ्चिदपि इति भावः। नास्ति किमपि कल्पान्त अनलः अपि किमपि कर्तुं न शक्नोति इति। अणिमादिभिः समृद्धिभिः सह त्वाम् आत्मबुद्ध्या चिन्तयतः तव भक्तस्य अभेदभावनया त्वत्सारूप्यं प्राप्तवतः पश्चात् त्वत्सायुज्यं लब्धवतः साधकस्य युगान्तप्रलये महाप्रलय अग्निः नीराजनविधिं विरचयति। महाप्रलय अग्निः अन्यथा किमपि कर्तुं न प्रभवति इत्यत्र अद्भुतं नास्ति इति। त्वद्देहोत्थिततेजोभिः किरणैः अणिमादिभिः आवृतां त्वाम् अहमिति भावयन् त्वत्समः भवेदिति आगमशास्त्रे कादिमते दत्तमस्ति। तस्य साधकस्य महासंवर्ताग्निः नीराजनविधिं विरचयति। किं लक्षणस्य तस्य महासंवर्ताग्निः नीराजनविधिं विरचयति? त्रिनयनसमृद्धिं त्रिणयतः साधकस्य पुनः त्वाम् अहमिति भावयतः। किं लक्षणां त्वां भावयतः? स्वदेहोद्भूताभिः घृणिभिः अणिमाद्याभिः अभितः त्वां यः अहमिति सदा भावयति तस्य संवर्ताग्निः
नीराजनविधिं विरचयति। अभेदोपासनया सायुज्यं प्राप्तवतः परमानन्दात्मनः साधकस्य प्रलयाग्निः अपि मङ्गलदीपतुल्यः भवति इति सारः। स्वदेहोद्भूताभिर्घृणिभिरणिमाद्याभिरभितो निषेव्ये नित्ये त्वामहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयनसमृद्धिं तृणयतो महासंवर्ताग्निर्विरचयति नीराजनविधिम्। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्ति। हरिः ओं श्रीगुरुभ्यो नमः। हरिः ओं। धन्यवादः।